श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमंभसि इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमंभसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमम् हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमम् इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमंभसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमम् त्वमिहासुरसङ्घानां पातालतलवासिनां त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठ परिघः सन्निवेशितः देवराज्ञा गिरिश्रेष्ठ परिघः सन्निवेशितः त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठ परिघः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यताम् त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तस्मात् संचोदयामि त्वाम् उत्तिष्ठ नगसत्तम तस्मात् संचोदयामि त्वाम् उत्तिष्ठ नगसत्तम तस्मात् संचोदयामि त्वाम् उत्तिष्ठ नगसत्तम तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तस्मात् संचोदयामि त्वाम् उत्तिष्ठ नगसत्तमा स एष कपिशार्दूलः त्वामुपैष्यति वीर्यवान् स एष कपिशार्दूलः त्वामुपैष्यति वीर्यवान् हनुमान् रामकार्यार्थम् भीमकर्मा खमाप्लुतः हनुमान् रामकार्यार्थम् भीमकर्मा खमाप्लुतः स एष कपिशार्दूलः त्वामुपैष्यति वीर्यवान् हनुमान् रामकार्यार्थम् भीमकर्मा खमाप्लुतः
अस्य साह्यं मया कार्यम् अस्य साध्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः इक्ष्वाकुहितवर्तिनः अस्य साह्यं मया कार्यम् अस्य साध्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः इक्ष्वाकुहितवर्तिनः मम इक्ष्वाकवः पूज्याः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव परं पूज्यतमास्तव मम इक्ष्वाकवः पूज्याः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव परं पूज्यतमास्तव अस्य साध्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकम् कुरु साचिव्यमस्माकम् नन कार्यमतिक्रमेत् न कार्यमतिक्रमेत् कुरु साचिव्यस्माकम् कुरु साचिव्यमस्माकम् नन कार्यमतिक्रमेत् न कार्यमतिक्रमेत् कर्तव्यम् अकृतं कार्यम् कर्तव्यम् अकृतं कार्यम् सता मन्युमुदीरयेत् सदा मन्युमुदीरयेत् कर्तव्यम् अकृतं कार्यम् कर्तव्यम् अकृतं कार्यम् सता मन्युमुदीरयेत् सदा मन्युमुदीरयेत् कुरु साचिव्यमस्माकम् न कार्यमतिक्रमेत् कर्तव्यम् अकृतं कार्यम् सदा मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि तिष्ठत्वेष कपिस्त्वयि सलिलादूर्ध्वमुत्तिष्ठ सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि तिष्ठत्वेष कपिस्त्वयि अस्माकम् अतिथिश्चैव अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः पूज्यश्च प्लवताम्बरः अस्माकम् अतिथिश्चैव अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः पूज्यश्च प्लवताम्बरः सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः चामीकरमहानाभ चामीकरमहानाभ देवगन्धर्वसेवित देवगन्धर्वसेवित चामीकरमहानाभ चामीकरमहानाभ देवगन्धर्वसेवित देवगन्धर्वसेवित हनुमांस्त्वयि विश्रान्तः हनुमान् स्वयि विश्रान्तः ततः शेषं गमिष्यति ततः शेषं गमिष्यति हनुमांस्त्वयि विश्रान्तः हनुमान् स्वयि विश्रान्तः ततः शेषं गमिष्यति ततः शेषं गमिष्यति चामीकरमहानाभ देवगन्धर्वसेवित हनुमान् स्वयि विश्रान्तः ततः शेषं गमिष्यति काकुत्स्थस्यानृशंस्यं च काकुत्स्थस्यानृशंसं च मैथिल्याश्च विवासनम् मैथिल्याश्च विवासनम् काकुत्स्थस्यानृशंस्यं च काकुत्स्थस्यानृशंसं च मैथिल्याश्च विवासनम् मैथिल्याश्च विवासनम् काकुत्स्थस्यानृशंस्यं च काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनम् मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि समीक्ष्यो दातुमर्हसि श्रमं च प्लवगेन्द्रस्य श्रमं च प्लवगेन्द्रस्य शमीत्योत्थातुमर्हसि समीक्ष्यो दातुमर्हसि काकुत्स्थस्यानृशंस्यंश्च मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य समीक्ष्यो दातुमर्हसि
हिरण्यनाभो मैनाको हिरण्यनाभो मैनाको निशम्य लवणाम्भसः निशम्य लवणाम्बसः हिरण्यनाभो मैनाको हिरण्यनाभो मैनाको निशम्य लवणाम्भसः निशम्य लवणाम्बसः उत्पपात जलातूर्णम् उत्पपात जलातूर्णम् महाद्रुमलतायुतः महाद्रुमलतायुतः उत्पपात जलातूर्णम् उत्पपात जलातूर्णम् महाद्रुमलतायुतः महाद्रुमलतायुतः हिरण्यनाभो मैनाको निशम्य लवणाम्बसः उत्पपात जलातूर्णम् महाद्रुमलतायुतः ससागरजलं भित्त्वा ससागरजलं भित्त्वा बभूवाभ्युत्युतस्तदा बभूवाभ्युत्थितस्तदा ससागरजलं भित्त्वा ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः दीप्तरश्मिर्दिवाकरः यथा जलधरं भित्त्वा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः दीप्तरश्मिर्दिवाकरः ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन समहात्मा मुहूर्तेन पर्वतः सलिलावृतः पर्वतः सलिलावृतः स महात्मा मुहूर्तेन समहात्मा मुहूर्तेन पर्वतः सलिलावृतः पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि दर्शयामास शृङ्गाणि सागरेण नियोजितः सागरेण नियोजितः दर्शयामास शृङ्गाणि दर्शयामास शृङ्गाणि सागरेण नियोजितः सागरेण नियोजितः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयै शृङ्गैः शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः सकिन्नरमहोरगैः शातकुम्भमयै शृङ्गैः शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः आदित्योदयसङ्काशैः आलिखद्भिरिवाम्बरम् आलिखद्भिरिवाम्बरम् आदित्योदयसङ्काशैः आदित्योदयसङ्काशैः आलिखद्भिरिवाम्बरम् आलिखद्भिरिवाम्बरम् शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः आलिखद्भिरिवाम्बरम् तप्तजाम्बूनदै शृङ्गैः तप्तजाम्बूनदै शृङ्गैः पर्वतस्य समुत्थितैः पर्वतस्य समुत्थितैः तप्तजाम्बूनदै शृङ्गैः तप्तजाम्बूनदै शृङ्गैः पर्वतस्य समुत्थितैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभम् अभवत् काञ्चनप्रभम् आकाशं शस्त्रसङ्काशम् आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभम् अभवत् काञ्चनप्रभम् तप्तजाम्बूनदै शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम्
अभवत् काञ्चनप्रभम् जातरूपमयै शृङ्गैः जातरूपमयै शृङ्गैः भ्राजमानैः स्वयं प्रभैः राजमाने स्वयं प्रभैः जातरूपमयै शृङ्गैः जातरूपमयै शृङ्गैः भ्राजमानैः स्वयं प्रभैः राजमाने स्वयं प्रभैः आदित्यशतसङ्काशः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः सोऽभवद्गिरिसत्तमः आदित्यशतसङ्काशः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः सोऽभवद्गिरिसत्तमः जातरूपमयै शृङ्गैः राजमानैः स्वयं प्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः तमुत्थितमसङ्गेन तमुत्थितमसङ्गेन हनुमानग्रतस्थितम् हनुमानग्रतस्थितम् तमुत्थितमसङ्गेन तमुत्थितमसङ्गेन हनुमानग्रतस्थितम् हनुमानग्रतस्थितम् मध्ये लवणतो यस्य मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः विघ्नोऽयमिति निश्चितः मध्ये लवणतो यस्य मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः विघ्नोऽयमिति निश्चितः तमुत्थितमसङ्गेन हनुमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः स तमुच्छितम् अत्यर्थम् समुचितमध्यर्थम् महावेगो महाकपिः महावेगो महाकविः स तमुच्छितम् अत्यर्थम् समुचितमध्यर्थम् महावेगो महाकपिः महावेगो महाकविः स तमुच्छ्रितम् अत्यर्थम् समुचितमध्यर्थम् महावेगो महाकपिः महावेगो महाकविः पुरसा पातयामास पुरसा पातयामास जीमूतमिव मारुतः जीमूतमिव मारुतः पुरसा पातयामास पुरसा पातयामास जीमूतमिव मारुतः जीमूतमिव मारुतः स तमुच्छ्रितम् अत्यर्थम् महावेगो महाकविः पुरसा पातयामास जीमूतमिव मारुतः स तथा पातितस्तेन स तदा पातितस्तेन कपिना पर्वतोत्तमः कपिला पर्वतोत्तमः स तथा पातितस्तेन स तदा पातितस्तेन कपिना पर्वतोत्तमः कपिला पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननाद च जगर्ष च ननाद च बुद्ध्वा तस्य कपेर्वेगम् बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननाद च जगर्ष च ननाद च स तथा पातितस्तेन कपिला पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननाद च तमाकाशगतं वीरम् तमाकाशगतं वीरम् आकाशे समुपस्थितः आकाशे समुपस्थितः तमाकाशगतं वीरम् तमाकाशगतं वीरम् आकाशे समुपस्थितः आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् अब्रवीत् पर्वतः कपिम् प्रीतो हृष्टमना वाक्यम् प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् अब्रवीत् पर्वतः कपिम् तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् मानुषं धारयन् रूपम् मानुषं धारयन् रूपम् आत्मा
आत्मनः शिखरे स्थितः आत्मनः शिखरे स्थितः मानुषं धारयन् रूपम् मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम त्वमिदं वानरोत्तम दुष्करं कृतवान् कर्म दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम त्वमिदं वानरोत्तम मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् विश्रमस्व यथा सुखम् निपत्य मम शृङ्गेषु निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् विश्रमस्व यथा सुखम् राघवस्य कुले जातैः राघवस्य कुले जातैः उदधिः परिवर्धितः उदधिः परिवर्धितः राघवस्य कुले जातैः राघवस्य कुले जातैः उदधिः परिवर्धितः उदधिः परिवर्धितः निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् राघवस्य कुले जातैः उदधिः परिवर्धितः सत्त्वां रामहिते युक्तम् सत्त्वान् रामहिते युक्तम् प्रत्यर्चयति सागरः प्रत्यर्चयति सागरः सत्त्वां रामहिते युक्तम् सत्त्वां रामहिते युक्तम् प्रत्यर्चयति सागरः प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् कृते च प्रतिकर्तव्यम् एष धर्म सनातनः एष धर्म सनातनः कृते च प्रतिकर्तव्यम् कृते च प्रतिकर्तव्यम् एष धर्म सनातनः एष धर्म सनातनः सत्त्वां रामहिते युक्तम् प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्म सनातनः सोऽयं तत्प्रतिकारार्थी सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वत्तः सम्मानमर्हति सोऽयं तत्प्रतिकारार्थी सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः बहुमानात् प्रचोदितः त्वन्निमित्तमनेनाहम् त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः बहुमानात् प्रचोदितः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः योजनानां शतं चापि योजनानां शतं चापि कपिरेष खमाप्लुतः कपिलेश कमाप्लुतः योजनानां शतं चापि योजनानां शतं चापि कपिरेष खमाप्लुतः कपिलेश कमाप्लुतः तव सानुषु विश्रान्तः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति शेषं प्रक्रमतामिति तव सानुषु विश्रान्तः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति शेषं प्रक्रमतामिति योजनानां शतं चापि कपिलेश कमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति तिष्ठ त्वं हरिशार्दूल तिष्ठ त्वं हरिशार्दूल मयि विश्रम्य गम्यताम् मयि विश्रम्य गम्यताम् तिष्ठ त्वं हरिशार्दूल तिष्ठ त्वं हरिशार्दूल मयि विश्रम्य गम्यताम् मयि विश्रम्य गम्यताम् तदिदं गन्धवत्स्वादु कदिदं गन्धवत्स्वादु कन्दमूलफलं बहु कन्दमूलफलं बहु तदिदं गन्धवत्सादु
तदिदं गन्धवत्स्वादु कन्दमूलफलं बहु कन्दमूलफलं बहु तिष्ठ त्वं हरिशार्दूल मयि विश्रम्य गम्यताम् तदिदं गन्धवत्स्वादु कन्दमूलफलं बहु तदा स्वाद्य हरिश्रेष्ठ तदा स्वाद्य हरिश्रेष्ठ विश्रम्यश्वो गमिष्यसि विश्रम्यश्वो गमिष्यसि तदा स्वाद्य हरिश्रेष्ठ तदा स्वाद्य हरिश्रेष्ठ विश्रम्यश्वो गमिष्यसि विश्रम्यश्वो गमिष्यसि अस्माकमपि सम्बन्धः अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै कपि मुख्यत्वयास्ति वै अस्माकमपि सम्बन्धः अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै कपि मुख्यत्वयास्ति वै तदा स्वाद्य हरिश्रेष्ठ विश्रम्यश्वो गमिष्यसि अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः महागुणपरिग्रहः प्रख्यातस्त्रिषु लोकेषु प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज प्लवगा मारुतात्मज वेगवन्तः प्लवन्तो ये वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज प्लवगा मारुतात्मज प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मजः तेषां मुख्यतमं मन्ये तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर त्वामहं कविकुञ्जर तेषां मुख्यतमं मन्ये तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर त्वामहं कविकुञ्जर अतिथिः किल पूजार्हः अदितिः किल पूजार्हः प्राकृतोऽपि विजानत प्राकृतोऽपि विजानत अतिथिः किल पूजार्हः अदितिः किल पूजार्हः प्राकृतोऽपि विजानत प्राकृतोऽपि विजानत तेषां मुख्यतमं मन्ये त्वामहं कविकुञ्जर अदितिः किल पूजार्हः प्राकृतोऽपि विजानत धर्मं जिज्ञासमानेन धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् किं पुनर्यादृशो भवान् धर्मं जिज्ञासमानेन धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः मारुतस्य महात्मनः त्वं हि देववरिष्ठस्य त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः मारुतस्य महात्मनः धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः